सत्यं व्रतेन वर्गञ्जामि नैवेद्यं निवेदयामि। ओम प्राणाय समाः ओम अपानाय समाः ओम व्यानाय समाः ओम उदानाय समाः ओम समानाय समाः ओम ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि। ओम प्राणाय समाः ओम अपानाय समाः ओम व्यानाय समाः ओम उदानाय समाः ओम समानाय समाः ओम ब्रह्मणे नमः। नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि।